सर्वेभ्यो नमः। देववाणी संस्कृतं यूट्यूब चलदृश्यं प्रति भवतां भवतीनां च हार्दं स्वागतम्। आशासे मित्राणि सर्वे भवन्तः भवत्यश्च कुशलिनः स्युः। वयं विचारक्रान्ति नाम्नः पुस्तकस्य स्वाध्यायं कुर्मः। स्वाध्यायस्य एका कक्षा सम्पन्ना। अद्य विचारक्रान्तेः द्वितीया कक्षा वर्तते। अत्र मानवजीवनस्य कृते अर्थात् अस्माकं सर्वेषां कृते जीवन उन्नत्यर्थम् अनेके अद्भुताः विचाराः सन्ति। तान् विचारान् भवतां भवतीनां च समीपे प्रापयितुम् अत्र प्रयत्नशीलो अहम्। शोभनम्। यतो हि देववाणी संस्कृतं यूट्यूब चलदृश्यं संस्कृत क्षेत्रे कार्यं कुर्वत् वर्तते। तस्मात् अस्माकं संस्कृत भाषा माध्यमेन अस्माकं संस्कृत भाषायां ये उत्तमाः विचाराः सन्ति तान् विचारान् भवन्तः भवत्याः च सर्वे जानीयुः इति अस्माकं मतम्। अस्माकं हार्दिकी आत्मीया च इच्छा वर्तते। शोभनम्। अस्तु, आरम्भं कुर्मः। अद्य विषयः वर्तते जीवनलक्ष्यम्। शोभनम्। गतकक्षायाम् अस्माभिः जीवनम् इति किं, जीवनं कथं भवितव्यम् इति विचारितम्। शोभनम्। जीवनलक्ष्यं नाम जीवनस्य लक्ष्यं। प्रत्येकं मनुष्यस्य जीवनस्य लक्ष्यं किं भवेत्, कथं भवेत्, कीदृशं भवेत्, कथं प्राप्नुयात् इति सर्वस्य विषयस्य अत्र विचारः क्रियते। शोभनः। सरला संस्कृत भाषा अस्ति। काठिन्येन न वदामि, सरलमाध्यमेन। शृणोतु ध्यानेन। दुःखस्य मूलकारणं शरीर चित्त मनः बुद्धि इंद्रियैः सह जीवात्मनः संयोगः। यदा वयं विचारं कुर्मः दुःखस्य कारणं किम्, दुःखं कथं जायते, प्रत्येकं मनुष्यस्य जीवने दुःखं कथं भवति, अहं दुःखितो कथं, भवती दुःखिता कथं, भवान् दुःखितः कथं, अस्माकं पुत्रः दुःखितः कथं, अस्माकं पुत्री दुःखिता कथं, अस्माकं पत्नी मम पत्नी दुःखिता इति किं, कथं, अस्य कारणं ज्ञातव्यम्। कारणं विना ज्ञात्वा कः अपि संसारे दुःखं निवारयितुं न शक्नोति। दुःखस्य निवारणं तदैव भवितव्यं यदा दुःखस्य कारणस्य ज्ञानं स्यात्। तत् कारणम् अत्र उक्तम्। दुःखस्य कारणं किम्?
अस्माकं दुःखानां कारणं किम्? किमुक्तम्? दुःखस्य मूल कारणम् अस्ति एतत् शरीरम् अस्ति। अस्मिन् शरीरे एकः आत्मा वसति, एकस्य आत्मनः निवासः अस्ति। मम शरीरे एकस्य आत्मनः निवासः अस्ति, भवतः शरीरे एकस्य आत्मनः निवासः अस्ति, भवत्याः शरीरे एकस्य आत्मनः निवासः अस्ति। सर्वेषां शरीराणां पृथक् पृथक् आत्मा वर्तते। एवं तु नास्ति अस्य शरीरस्य यः आत्मा स एव आत्मा भवतः शरीरस्य स्यात्, न, पृथक् आत्मा। शरीरं चित्तम् एकं चित्तं भवति। चित्तं नाम चित्ते संस्काराणां निवासः भवति, अर्थात् संस्काराः तत्र तिष्ठन्ति। चित्तम् आधारं भवति। मनः भवति, बुद्धिः भवति। शरीर, चित्त, मनः, बुद्धि, इंद्रिय इत्येतैः सह आत्मनः संयोगः। यदा आत्मनः संयोगः इत्येतैः सह न भवति तदा दुःखस्य अनुभूतिः न भवति। एषः सिद्धान्तः। का सिद्धान्तः? दुःखस्य अनुभूतिः अस्माभिः कदा भवति? यदा आत्मनः शरीरस्य चित्तस्य मनसः बुद्धेः इंद्रियाणां च परस्परं संयोगः भवति, तदा दुःखस्य अनुभूतिः भवति। यदा आत्मा शरीरात् निर्गतः भवति तदा दुःखस्य अनुभूतिः एव न। सर्वैः ज्ञातम्। यदा शरीरेण सह आत्मना संयोगः भवति तस्मिन्नेव काले इंद्रियैः सह अपि भवति, चित्तेन अपि सह भवति, मनसा सह अपि भवति, बुद्ध्या अपि सह भवति। मूल कारणम् एवम् अस्ति। जीवात्मनः शरीर, चित्त, मनः, बुद्धि, इंद्रियैः सह संयोगः। तदा यदि दुःखस्य अस्य संयोगस्य कारणम् अविद्या अस्ति, तदा मनसि प्रश्नः जातः, अस्य संयोगस्य कारणं किम्? तस्य उत्तरम् अत्र दत्तम्, अविद्या, अज्ञानम्। अविद्या। संयोगः कथं भवति? आत्मा शरीरेण सह कथं संयुज्यते? यतो हि आत्मनि यदा अविद्यायाः विद्यमानता भवति। अस्मिन् संसारे दुःखानि त्रिधा सन्ति। इदानीं दुःखस्य विभागः क्रियते। सर्वेषां दुःखानाम् अत्र त्रिविभागाः सन्ति, त्रयः विभागाः सन्ति। तेषां नाम एकम् आध्यात्मिकं दुःखं, द्वितीयम् आधिभौतिकं दुःखं, तृतीयम् आधिदैविकं दुःखं च। शोभनम्। इदानीं प्रश्नः जायते आध्यात्मिकं दुःखं किं भवति, आदिभौतिकं दुःखं किं भवति, आदिदैविकं दुःखं किं भवति? तस्यापि ज्ञानं भवेत्। तदर्थम् अग्रे आत्मना कृतैः दोषैः अविद्या, मूर्खता, स्वार्थतादिभिः प्राप्तं दुःखम् आध्यात्मिकं
दुःखम अभिधीयते। आध्यात्मिकम दुःखम नाम किम? उत्तरम अत्र दत्तम। आत्मना कृताः दोषाः। कीदृशाः दोषाः? अविद्या, अज्ञानम, अविद्यायाः प्राप्तिः, मूर्खता, स्वार्थता इत्यादिभिः प्राप्तं दुःखम। यदा वयम अविद्यया स्वमूर्खतया स्वस्वार्थतया च यानि दुःखानि प्राप्नुमः तेषां दुःखानां नाम भवति आध्यात्मिकं दुःखम्। दुःखम् अभिधीयते, कथ्यते। प्राकृतिक विपद्भिः, प्लवन, भूकंप, अकालादिभिः प्राप्तं दुःखम् आधिदैविकं दुःखम् अभिधीयते। सरलम् अस्ति, अत्र मया अनुवादितः अस्ति सरलतया। किं? प्राकृतिकभिः विपद्भिः, ये याः प्राकृतयः विपदः भवन्ति, विपदः नाम विपत्तयः भवन्ति, अकस्मात् आगच्छन्ति, तत्र वयं हेतवः न भवामः। प्लवनं नाम बाण, भूकंप जानन्ति सर्वे। अकाल नाम अर्थात वृष्टिकाले अवृष्टिः स्यात्, अथवा वृष्टेः आधिक्यं स्यात् इति नाम अकाल। इत्यादिभिः प्राप्तं दुःखं किम् उच्यते? आधिदैविकं दुःखम्। शोभनम्। अन्यैः मनुष्य पशु पक्षी सर्पादिभिः प्राणिभिः प्राप्तं दुःखम् आदिभौतिकम् अभिधीयते। इदानीं क्रमस्य भङ्गः जातः। परं तत्र प्रथमे मया उक्तम् आध्यात्मिकम्, आदिभौतिकम्, आदिदैविकम्, परन्तु अत्र व्याख्यानं तथैव नास्ति। एवं क्रमः अस्ति, आध्यात्मिकं प्रथमं, तदनन्तरम् आदिदैविकम् आसीत्, तदनन्तरम् अन्ते आदिभौतिक दुःखस्य परिभाषा दीयते। तो अन्यैः मनुष्यैः पशुभिः पक्षिभिः सर्पादिभिः प्राणिभिः प्राप्तं दुःखं, लब्धं दुःखं किम् उच्यते? आधिभौतिकं दुःखम्। यदा कश्चित् मनुष्यः मां ताडयति तदा यत् दुःखं भवति, अथवा अन्यैः पशुभिः मह्यं प्रदत्तं दुःखं, तद्दुःखं पीड़ा। अर्थात यस्य दुःखस्य कारणम् अन्ये मनुष्याः भवन्ति, अन्ये पशवः प्राणिनः, ये सांसारिक जीवात्मनः अर्थात शरीरधारिणः प्राणिनः भवन्ति, तेभ्यः प्राप्तं दुःखम् आधिभौतिकं दुःखम् उच्यते। समीचीनम्। इदानीं स्पष्टम्। आध्यात्मिकं दुःखं किम्, आदिभौतिकं दुःखं किम्, आदिदैविकं दुःखं किम् इति अवगतम्। अग्रे समस्त दुःखेभ्यो मोचनं पूर्णानन्दस्य च प्राप्तिः एव मनुष्य जीवनस्य मुख्यं लक्ष्यम् अस्ति। अस्य मानव शरीर योनेः मुख्यं कर्तव्यं किम् अस्ति? किं प्रापणीयं? धनं प्रापणीयं? न। ऐश्वर्यादिकं प्रापणीयं? न। अत्र उच्यते
समस्त दुखेभ्यः मोचनम, यत्र समस्ताम माने समेषाम दुःखानाम अभावः स्यात्, तादृशी अवस्था प्रापणीया। तादृशी अवस्था के मुच्यते पूर्णानंदस्य प्राप्तेः। पूर्णानंदस्य प्राप्ते नाम मोक्षस्य प्राप्तिः, ईश्वरस्य प्राप्तिः। मनुष्यस्य मुख्यं लक्ष्यं शास्त्रेषु वर्णितमस्ति। तस्मात् अस्माभिः सर्वैः किं कर्तव्यम्? एतत् ज्ञातव्यम् अस्माकम् अस्य शरीरस्य, मनुष्यस्य शरीरस्य किं मुख्य लक्ष्यं किम् अस्ति? खादनं पिबा पानम् इत्यादिकं न, दर्शनम् इत्यादिकं न, श्रवणम् इत्यादिकं न। एतानि सर्वाणि गौण प्रयोजनानि, गौण लक्ष्याणि सन्ति। मुख्य लक्ष्यं किम् अस्ति? ईश्वर प्राप्तिः। अस्यामेव योनौ, मनुष्य योनौ एव ईश्वरस्य प्राप्तिः भवति। इतः अन्यासु योनिषु ईश्वरस्य प्राप्तिः न कदाचित् भवितुमर्हति। तस्मात् मनुष्य योनेः मुख्यं लक्ष्यं किं वर्णितं शास्त्रेषु ऋषिभिः? मोक्षः, ईश्वर प्राप्तिः, पूर्णानंदस्य प्राप्तिः। केवलं योगानुष्ठानाद् एव मनुष्यः एतत् प्राप्तुं शक्नोति। प्रत्येकं मनुष्यः स्वस्य मुख्य लक्ष्यस्य प्राप्तिं कथं कर्तुं शक्नोति? योगानुष्ठानात्, योगाचरणात्। अष्टांग योगः वर्तते, महर्षि पतंजलिना प्रणीतः योग विद्या। तत्रैव अष्टांग योगः एकः विभागः अस्ति। तत्र यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः अष्टावंगानि इति उक्तम् एकं सूत्रम्। अष्टांग योगस्य आचरणात् एव मनुष्याः स्वस्य मुख्यस्य लक्ष्यस्य प्राप्तिं कर्तुं शक्नोति। तस्मात् किं करणीयम्? अस्माभिः सर्वैः एकमनसा एकचिन्तनेन योगस्य आचरणं कर्तव्यम्। शोभनम्। योग यमस्य पालनं, नियमस्य पालनं, यम नियम आसनस्य पालनं, प्राणायामस्य पालनं, प्रत्याहारस्य पालनं, धारणायाः पालनं, समाधेः पालनम् इति। तदा अस्माकं सर्वेषां दुःखानां निवृत्तिः भविष्यति। इतो अग्रे अस्ते एतत् जीवनं न भोग विलास पाश धूम्रपान मत्स्यादि मांस भक्षण मदिरापान भ्रमण मनोरंजनार्थम अस्ति। एवमपि ज्ञातव्यम् अस्माभिः सर्वैः यत् एतदस्माकं मनुष्य जीवनम् अस्ति। इदानीं वयं लोके पश्यामः जनाः किं चिन्तयन्ति? ईट ड्रिंक एंड मैरी, एतत् अस्य जीवनस्य लक्ष्यम्। तदा उक्तं न, एतत् जीवनम् एतदर्थं नास्ति, भोगस्य कृते नास्ति, विलासस्य कृते नास्ति, पाषाणां कीडनार्थं नास्ति, धूम्रपानस्य कृते नास्ति। ये मनुष्याः यदा धूम्रपानं कुर्वन्ति तदा अहं चिन्तयामि एते महामूर्खाः सन्ति। धनं व्ययीकृत्वा ते धूमं निस्सारयन्ति। धनं व्ययीकृत्वा 10 रूप्यकाणि 50 रूप्यकाणि 100 रूप्यकाणि कृत्वा
धूमपानार्थम नास्ति, मत्स्यादीनां मांस भोजनार्थमपि नास्ति, मदिरापानाय अपि न वर्तते महोदय। ये अनेके जनाः मदिरापानेन सुखस्य अनुभूतिं कुर्वन्ति, कथयन्ति मदिरापानानन्तरं तु महतः सुखस्य अनुभूतिः भवति, ते महामूर्खाः सन्ति। एतत् जीवनं मदिरापानस्य कृते नास्ति, भ्रमण मनोरंजनार्थस्य कृते अपि नास्ति। भ्रमणं कर्तव्यं, मनोरंजनं कर्तव्यं, परन्तु अस्य जीवनस्य, मनुष्यस्य जीवनस्य मुख्यं लक्ष्यं भ्रमणार्थं मनोरंजनार्थं नास्ति। सर्वदा भ्रमणम् एव कर्ता क्रियमाणं भवेत्, न न न न न, यदा कदाचित् भ्रमणमपि भवेत्, परन्तु मुख्य लक्ष्यं किमस्ति? सर्वदुःखानाम् अभावः। सुख अपितु सेवया अन्येभ्यः सुख सुविधा दानार्थं साधनतया आत्मतृप्त्यर्थम अखंड सुख पूर्ण संतुष्टि प्राप्त्यर्थम चास्ति। अपितु किमस्ति? अस्य विपरीतं किम? सेवया अन्येभ्यः। वयं सर्वे सेवा माध्यमेन अन्येनां प्राणिनां सुखस्य हेतवः स्युः। सेवया अन्येभ्यः सुख सुविधा दानार्थम साधनतया आत्मतृप्त्यर्थम, माने आत्मनापि तृप्तिः भवेत्, अखंड सुख पूर्ण संतुष्टि प्राप्त्यर्थम च। अखंड सुख नाम पूर्णानंदस्य प्राप्त्यर्थम वर्तते। तादृशः अस्माभिः प्रयत्नः कर्तव्यः, येन प्रयत्नेन पूर्णानंदस्य प्राप्तिः भवेत् अस्माकं सर्वेषाम्। एतदर्थम् एव इदं जीवनरत्नं प्राप्तम्। एतदर्थम् उपर्युक्तं तदर्थम् एव एतत् मनुष्य जीवनं प्राप्तम्। तस्मात् मनुष्य जीवनस्य नाशः कदापि न कर्तव्यः। अर्थात अस्माकं जीवनं व्यर्थं न स्यात्। सर्वथा सचेताः स्याम। प्रत्येकं मनुष्यः सचेताः भवेत्, जागरूकः भवेत्, तदा मुख्यस्य लक्ष्यस्य जीवनस्य प्राप्तिः भवति। शोभनम् इतोपि अग्रे बहु अस्ति, अस्यां कक्षायां तु न भवितुम् अर्हति, तो इतो आगामिन्यां कक्षायां स्वाध्यायं करिष्यामः। शोभनम् अग्रे अत्रैव विरमामः। इदानीम् अत्र कमेंट माध्यमेन लिखन्तु कियत् प्रतिशतम् अवगमनं भवति। अहं तु संस्कृतेन एव वक्ष्यामि, संस्कृतेन एव अत्र विवरणं दास्यामि, हिंदी भाषया न। यतोहि अन्याः कक्षाः हिंदी माध्यमेन अहं पाठयामि। ये संस्कृत भाषा संभाषणे आत्मनः कुशलतां प्राप्तुम् इच्छन्ति, तेषां कृते एषा कक्षा अस्ति। कुशलता प्राप्त्या सह एव जागरूकता अपि भवति। अस्तु, सर्वेभ्यो नमः।